ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफल हेतुर्भूर्मा ते संगोस्त्वकर्मणि। मा कर्मफल हेतुर्भूर्मा ते संगोस्त्वकर्मणि। मा कर्मफल हेतुर्भूर्मा ते संगोस्त्वकर्मणि। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। श्रीभगवानुवाच। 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 प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान्। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम्। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मो अङ्गानीव सर्वशः। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। विषया विनिवर्तन्ते निराहारस्य देहिनः। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते। सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते। सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते।
संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते इन्द्रियाणां हि चरतां यन्मनोनुविधीयते इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी या निशा सर्वभूतानां तस्यां जागर्ति संयमी या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् आपूर्यमानमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् आपूर्यमानमचल प्रतिष्ठं समुद्रमापं प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति निर्ममो निरहङ्कारः स शान्तिमधिगच्छति निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति एषा भ्रामी स्थितिः पार्थ नैनां प्राप्य विमुह्यति एषा भ्रामी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं मृच्छति हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे